अथैकादशोऽध्यायः श्रीशुक उवाच गोपानन्दादयः श्रुत्वा द्रुमयोपततोरवं तत्र जग्मो कुरु श्रेष्ठ निर्घातभयशङ्किताः भूम्यान् निपतितौ तत्र ददृशुर्यमलार्जुनो बभ्रमुस्तदविज्ञाय लक्ष्यं पतनकारणम् उलूखलं विकर्षन्तं दाम्नाबद्धं च बालकम् कस्येदं कुत आश्चर्यम् उत्पात इति कातराः बालाहूचुरनेनेति तिर्यगतमुलुखलम् विकर्षता मध्यगेन पुरुषावप्य चक्ष्महि न ते तदुक्तं जगृहोर्न घटेतेति तस्य तत् बालस्योत्पाटनं तर्वोः केचित् सन्दिग्धचेतसः उलूखलं निकर्षन्तं दाम्नाबद्धं स्वमात्मजं विलोक्यानन्दप्रहसत् वदनो विमोमोचः गोपीभिस्थोभितो नृत्य भगवान् बालवत् क्वचित् उद्गायते क्वचिन्मुग्धस्तद्वशो दारुयन्त्रवत् बिभर्ति क्वचिदाज्ञप्तः पीठकोन्मानपादुकं बाहुक्षेपं च कुरुते स्वानां च प्रीतिमावहन् दर्शयंस्तद्विदां लोक आत्मनो भृत्यवश्यताम् व्रजस्यो वाह वैहर्षं भगवान् बालचेष्टितैः क्रीणीहि भो फलानीति श्रुत्वा सत्वरमच्युतः फलार्थिधान्यमादाय ययौ सर्वफलप्रदः फलविक्रयिणी तस्य च्युतधान्यं करद्वयं फलैरपूरयद्रत्नैः फलभाण्डमपूरि च सरित्तीरगतं कृष्णं भग्नार्जुनमथाह्वयत् रामं च रोहिणी देवी क्रीडन्तं बालकैर्भृशम् नोपेयातां तदाहूतो क्रीडासङ्गेन पुत्रको यशोदां प्रेषयामास रोहिणी पुत्रवत्सलां क्रीडन्तं सासुधं बालैरतिवेलं सहग्रजं यशोदा जोहवीत् कृष्णं पुत्रस्नेहस्नुतस्तनि कृष्णकृष्णारविन्दक्षतातयेहि स्तनं पिब अलं विहारैक्षुत्क्षान्तः क्रीडाश्रान्तोऽसि पुत्रक हे रामागच्छ ताताशु सानुजकुलनन्दन प्रातरेव कृताहारस्तद्भवान् भोक्तुमर्हति प्रतीक्षते त्वां दाशार्ह भोक्ष्यमाणो व्रजाधिपः
ह्यावयो प्रियं देहि स्वगृहाण्यात बालकाः धूलिधूसरिताङ्गस्त्वं पुत्रमज्जनमावह जन्मर्क्षमद्य भवतो विप्रेभ्यो देहि गा शुचिः पश्य पश्य वयस्यांस्ते मातृमृष्टान् स्वलङ्कृतान् त्वं च स्नातकृताहारो विहरस्व स्वलङ्कृतः इत्थं यशोदातमशेषशिखरम् मत्वा सुतं स्नेहनिबद्धधीर्नृप हस्ते गृहीत्वा सह राममच्युतं नीत्वा स्ववाटं कृतवत्यथोदयं गोपवृद्धामहोत्पातानु भूय बृहद्वने नन्दादय समागम्य व्रजकाय ममन्त्रयन् तत्रोपनन्दनामाह गोपो ज्ञानवयोधिकः देशकालार्थतत्त्वज्ञः प्रियकृद्रामकृष्णयोः उत्थातव्यमितोऽस्माभिर्गोकुलस्य हितैषिभिः आयान्त्यत्र महोत्पाता बालानां नाशहेतवः मुक्तकथञ्चेत्राक्षस्य बालज्ञा बालको ह्यसो हरेरनुग्रहाणूनम् अनश्चोपरि नापतत् चक्रवातेन नीतोऽयं दैत्येन विपदं वियत् शिलायां पतितस्तत्र परित्रात सुरेश्वरैः यन्न म्रेत द्रुमयोरन्तरं प्राप्य बालकः असावन्यतमो वापे तदप्यच्युत रक्षणम् यावदोत्पातिकोरिष्टो व्रजं नाभिभवेदितः तावद्बालानुपादाय यास्यामोऽन्यत्र सानुगाः वनं वृन्दावनं नाम पशव्यं नवकाननं गोपगोपी गवां सेव्यं पुण्याद्रेतृणविरुधं तत्तत्राद्यैव यास्यामः शकटान् युङ्क्तमाचिरं गोधनान्यग्रतो यान्तो भवतां यदि रोचते तच्छ्रुत्वैकधियो गोपाः साधु साद्वितेन वादिनः व्रजान् स्वान् स्वान् समायुज्य ययोरूढपरिच्छदाः वृद्धान् बालान् स्त्रियो राजन् सर्वोपकरणानि च अनस्वारोप्य गोपाला यत्ता अर्थशरासनाः गोधनानि पुरस्कृत्य शृङ्गाण्या पूर्य सर्वतः तोर्यघोषेण महता ययो सह पुरोहिताः गोप्यरूढरथानूत्न कुचकुङ्कुमकान्तयः कृष्णलीला जघुप्रीता निष्ककण्ठ्यसुवाससः
तथा यशोदारोहिण्या वेघंशकटमास्तिते रेजतो कृष्णरामाभ्यां तत्कथाश्रवणोत्सुके वृन्दावनं संप्रविश्य सर्वकालसुखवहम् तत्र चक्रोर्व्रजावासं शकटैरर्धचन्द्रवत् वृन्दावनं गोवर्धनं यमुनापुलेनानि च वीक्ष्यासीदुत्तमा प्रीते राममाधवयोर्नृप एवं व्रजकसाम्प्रीतिं यच्छन्तो बालचेष्टितैः कलवाक्ये स्वकालेन वत्सपालो बभूवतु अविदूरे व्रजभुवः सह गोपालदारकैः चारयामास तुर्वत्सान् नानाक्रीडापरिच्छदौ क्वचिद्वादयतो वेणुं क्षेपणे क्षिपत क्वचित् क्वचित्पादै किङ्किनीभिः क्वचित् कृत्रे मगो वृषैः वृषायमाणो नर्दन्तो युधाते परस्परम् अनुकृत्य ऋतैर्जन्तुंश्चेरतु प्राकृतौ यथा कदाचिद्यमुनातीरे वत्सांश्चारयतो स्वकैः वयस्यै कृष्णबलयोर्जिघांसुर्दैत्य आगमत् तं वत्सरूपिणं वीक्ष्य वत्सयूथ गतं हरिः दर्शयन् बलदेवाय शनैर्मुग्ध इव सदत् गृहीत्वा परपादाभ्यां सह लाङ्गूलमच्युतः भ्रामयित्वा कपित्ताग्रे प्राहिणोन्गतजीवितम् स कपित्तैर्माकायः पात्यमानै पपातः तं वीक्ष्य विस्मिता बालाः शशंसुस्साधु साध्विते ते वाश्च परिसन्तुष्टा बभूव पुष्पवर्षिणः तौ वत्सपालको भूत्वा सर्वलोकैकपालको सप्रातराशो गोवत्सांश्चारयन्तो विचेरतुः स्वं स्वं वत्सकुलं सर्वे पाययिष्यन्त एकदा गत्वा जलाशयाभ्यासम् पाययित्वा पपोर्जलम् ते तत्र ददृशुर्बाला महासत्त्वमवस्थितं तत्र सुर्वज्रनिर्भिन्नं गिरिशृङ्गमिवच्युतम् स वै बको नाम महान् असुरो बकरूपधृक् आगत्य सहसा कृष्णं तीक्ष्णतुण्डो ग्रसद्बली कृष्णं माभकग्रस्तं दृष्ट्वा रामादयोर्भकाः बभूवोरिन्द्रियाणीव विना प्राणं विचेतसः तं तालुमूलं प्रदहन्तमग्निवत् गोपालसूणुं पितरं जगद्गुरोः चर्दसद्योतेरुषाक्षतम्बक तुण्डेन हन्तुं पुनरभ्यपद्यत तमापतन्तं स निगृह्य तुण्डयोर्दोर्भ्याम्बकं कंस सखं सतां पतिः
पश्यत्सु बालेषु ददार लीलया मुदा वहो वीर नवद्दिवौकसाम् तदाबकारिं सुरलोकवासिनः समाकिरन्नन्दन मल्लिकादिभिः समीडिरे चानक शङ्क संस्तवैस्तद्वीक्ष्य गोपाल सुता विसिस्मिरे मुक्तं बकास्याधोपलभ्य बालका रामादय प्राणमिवैन्द्रियो गणः स्थानागतं तं परिरभ्य निर्वृताः प्रणीयवत्सान् व्रजमेत्यतज्जगुः श्रुत्वा तद्विस्मिता गोपा गोप्यश्चातिप्रियद्रुताः प्रीत्यागतमिवौत्सुक्याक्षन्तृषीतिक्षणाः अहो बतास्य बालस्य बहवो मृत्यवो भवन् अप्यासीत् विप्रियं तेषां कृतं पूर्वं यतो भयम् अथाप्यभिभवन्त्येनं नैव ते घोरदर्शनाः जिघांस यैनमासाद्य नश्यन्त्यग्नौ पतङ्गवत् अहो ब्रह्म विदां वाचो न सत्या सन्ति करिहि चेत् गर्गो यदाह भगवान् अन्वभावी तथैव तत् इति नन्दादयो गोपाः कृष्णरामकथां मुदा कुर्वन्तो रममाणाश्च न विन्दन् भववेदनाम् एवं विहारे कौमारैः कौमारं जहतुर्व्रजे निलायनै सेतुबन्धैर्मर्कटोत्प्लवनादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वत्स भगवधो नामैकादशोऽध्यायः।